रथीनां वाजानां सत्पातिं पदिं सत्पातिमिति पतिमिति पदिं चक्षेते स इन्द्रवाजिनाः वाजिनो मा भेम शवसस्पते पत इति पते प्रणो नमः नो नमो अपाराजितमित्यपाराजितं पूर्वीरिन्द्रस्य रातयो न विदस्यन्त्यूतयाः ऊतय इत्यूतयाः यदि वाजस्य गोमातः स्तोतृभ्यः गोमात इति गोमातः स्तोतृभ्यो मह्नाते मखमिति मखम् पुरां भिन्दुर्युवा कविः कविरमितोजा अजायत अमित ओजा इत्यमित ओजाः अजायतेत्यजायत इन्द्रो विश्वस्य कर्मणो धर्ता वज्री पुरुष्टुतः पुरुष्टुत इति पुरुष्टुतः त्वं बलस्य गोमातः गोमातो गोमात इति गोमातः अवः अवो अद्रिवः